अष्टादशस्तवकः रूपविशेषाः कुण्डलिनी समुल्लासाश्च प्रहर्षणे वृत्तम्। धुन्वन्त्यस्तिमिरततिं हरितटीनां धिन्वन्त्यः पुरमथनस्य लोचनानि स्कन्दाम्बाहसितरुचो हरन्तु मोहम् सान्द्रं मे हृदयगतं प्रसह्य सद्यः तन्मानाविनतहितं विरोधिवर्गम् धुन्माना बुधजनमोद मादधाना सम्राज्ञी त्रिदिवधरा रसातलानां रुद्राणि भणतु शुभानि मत्कुलस्य योऽम्बत्वां हृदि विदधत्तटिप्रकाशां पीयूषद्युतिमदहुन्मुखारविन्दाम् अन्यत्तु स्मृतिपथतो धुनोति सर्वं कामारे सुदति न तस्य भुव्यसाध्यम् कालाभ्रद्युतिमसमानवीर्यसारां शक्त्यूर्मिभ्रमकरशुक्लघोरदंष्ट्रां यो धीरो मनसि दधाति भर्गपत्नी त्वामस्य प्रभवति सङ्गरेषु शस्त्रम् यः प्राज्ञस्तरुणदिवाकरोज्ज्वलाङ्गीं तन्मङ्गित्रिपुरजितो विचिन्तये त्वां तस्याज्ञां दधति शिरस्सु फुल्लजाजी मालां वा धरणिजुषो वशे भवन्तः योराकाशशधरकान्तिसारशुभ्रां बिभ्राणां करकमलेन पुस्तकत्वां भूतेषु प्रभुमसकृत्प्रबोधयन्तीं ध्यायेद्भाग्भवति वशीस्य नाकदूती। सरस्वती देवी श्लोकम् इति। जानीमो भगवति भक्तचित्तवृत्ते स्तुल्यं त्वं सपदि दधासि रूपमग्र्यं प्रश्नोऽयं भवति न गाधिनाथकन्ये रूपं ते मदयति कीदृशं स्मरारिं चारु स्यादलमिति वक्तुमम्ब शक्यं रूपं ते न वदति कोऽपि कीदृशं वा सम्मोहं परमुपयान्ति कान्तिभाण्डे कामारेरपि नयनानि यत्र दृष्टे सङ्कल्पः किमु तव भूषणान्यभूवं शिल्पीन्दः किमु विधतु यथात्र लोके तत्स्वर्णं भगवति कीदृशं मणीनां किं रूपं भवति च तत्र योजितानां यान्यङ्गान्यखिलमनोज्ञसारभूता ज्ञेतेषामपि किमु भूषणैरुमेते आहो स्विल्ललिततमानि भान्ति भूयो भूषाभिर्विकृततमाभिरप्यमूनि मुक्ताभिर्भवति तवाम्ब किं नु हारः पीयूषद्युतिकरसारनिर्मलाभिः मुण्डैर्वाघलघलशब्दमादितद्भिः सङ्घर्षात्रिभुवन सार्वभौमभामे वस्त्रं स्याद्यदि तव सर्वशास्त्रगम्ये कार्पासं दिवि च तद्भुवनोऽनुमेयः क्षौमं चेद्भगवति तस्य हेतुभूताः कीटास्युर्गगनजगत्यपीति वाच्यम्
रुद्रस्य प्रियदयिते धवासुरद्रुर्भूषाणां मणिकनकप्रकल्पितानां वस्त्राणामपि मनसे परं हितानां कामन्ते भवति समर्पकः समर्थः सुस्कन्धो बहुविटपः प्रवालशोभी संफुल्लप्रसवसुगन्धवासिताशः वृक्षः किं भगवति कल्पनामकोऽयं सङ्कल्पः किमु तव कोऽपि देवि सत्यः सङ्कल्पान् भवति कल्पपादपोऽन्यः स्वर्धोग्री पुनरितरानकुण्डलिन्याः यः कुर्याद्वयमिदमुद्गतात्मवीर्यं कारुण्यात् तव भुवि चास्य नाकभाग्यम् आपीनं भवति सहस्रपत्रकञ्जम् वत्सोऽस्याः पटुतरमूलकुण्डवह्निः दोग्धात्मा दहरसरोरुहोपविष्टो मौनं स्यात् सुरसुरभिस्तनूषु दोहः द्योग्ध्यास्ते भगवति दोहनेन लब्धम् वत्साग्निप्रथमनिपानसद्रवायाः दुग्धं स्वाद्वमृतमयं पिबन्ममात्मा सन्तृप्तो न भवति दुर्भरोऽस्य कुक्षिः वत्सोऽग्निः पिबति दृढाङ्घ्रिरम्बपश्चात् अश्रान्तं पिबति दुहन् पुरोऽन्तरात्मा वृद्धिं च प्रजति पयः प्रतिप्रदोहम् दोग्ध्यास्ते द्रव इह कुण्डलिन्यपारः सोमस्य द्रवमिममाहुरम्ब केचिद् दुग्धाब्धेरमृतरसं गदन्ति केऽपि भाष्पं केऽप्यभिदधते तु कौलकुण्डम् तीनोधस्रवमितरे भणन्ति धेनोः मूले तं जलदनलप्रकाशरूपा वीणायां प्रबलमहामदोष्मरूपा शीर्षाब्जे सततगणत्रसस्वरूपा भ्रूमध्ये भवशिलसत्तटिस्वरूपा हार्दे चेदवतरसिंह पुण्डरीके छायावत्सकलमपि प्रपश्यसि त्वम् आरूढा दशशतपत्रमद्रिपुत्री स्याश्चेत्त्वं भनसि जगत्सुधासमुद्रम् नेत्राभ्यां सरसिरुहच्छदायताभ्यां वक्त्रेण प्रविमलहासभासुरेण प्रत्यक्षा मम मनसः पुरः पुरन्ध्री कामारेः परिणतमस्मदीयभाग्यम् पुण्यानां परिणतिरेव भूतभर्तुः सिद्धानां बलनिधिरेव कोऽपि गूढः भक्तानां दृढतरिरेव शोकसिन्धौ मग्नानां मम जननी महीध्रपुत्री उद्धर्तुं विनतजनं विषादगत्तात् संस्कर्तुं भुवनहिताय योगयुक्तं संहर्तुं खलकुलमद्धतं च दर्पात् भर्गस्य प्रियतरुणी सदा सदीक्षा मृद्वीका मधुरतया सुधा महिम्ना गाम्भीर्यास्तुरतटिनीं च निर्जयन्ती शर्वाणी चरितपरा प्रहर्षिणीनां श्रेणीयं जयतु गणेश्वरेण बद्धा
इति श्रीभगवन्महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे 18 स्तवकः समाप्तः।